ओम श्रीं ह्रीं क्लीं ग्लौं गं गणपतये नमः वरवरद सर्वजनं मे वशमानय स्वाहा। ओम ऐं ह्रीं श्रीं श्रीमात्रे नमः शिवशक्त्यैकरूपिण्ये नमः। ओम नमः शिवाय। ओम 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 श्री गुरुभ्यो नमो गिरिजल वेणुगोपाल दत्तात्रेय नमः। ओम श्री रामचंद्र परब्रह्मणे नमः। ओम श्रीं राम रामाय नमः। ओम श्रीं श्रियै नमः। श्रीरामकवचम् अगस्त्युवाच आजानुबाहुमरविन्ददलायताक्षो आजन्मसुन्दरसहासमुखप्रसादं श्यामो गृहीतचरचापमुदाररूपो रामं स राममभिराममनुस्मरामि। अस्य श्री रामकवचस्य अगस्त्य ऋषिः अनुष्टुप् छन्दः सीतालक्ष्मणोपेतः श्रीरामचन्द्रो देवता श्रीरामचन्द्रप्रसादसिद्ध्यर्थे जपे विनियोगः। अदध्यानं नीलजीमूतसङ्काशं विद्युद्वर्णाम्बरावृतं कोमलाङ्गं विशालाक्षं युवानमतिसुन्दरम् सीतासौमित्रिसहितं जटामुकुटधारिणं सासितूणधनुर्बाणपाणिं दानवमर्दनं यथा चोरभये राजभये शत्रुभये तथा ध्यात्वा रघुपतिं क्रुद्धं कालानलसमप्रभं क्षीरकृष्णाजिनधरं भस्मोद्धूलितविग्रहम् आकर्णाकृष्णवीक्षिककौदण्डभुजमण्डितं रणे रिपून् रावणादीं तीक्ष्णमार्गणवृष्टिभिः संहरन्तं महावीरमुग्रमैन्द्ररथस्थितं लक्ष्मणाद्यैर्महावीर्यैर्वृतं हनुमदादिभिः सुग्रीवाद्यैर्महावीरैः शैलवृक्षगरोद्यतैः वेगात्करालहुङ्कारैर्भुभुक्कारमहारवैः नदद्भिः परिवादद्भिः समरे रावणं प्रति श्रीरामशत्रुसङ्घान्मे हना मर्दय खादय भूतप्रेतपिशाचादीं श्रीरामासु विनाशय। एवं ध्यात्वा जपेन्द्रहमकवचं सिद्धिदायकं सुतेक्ष्णवज्रकवचं शृणुवक्ष्याम्यनुत्तमम् अध कवचं श्रीरामः पातु मे मूर्ध्नि पूर्वे च रघुवंशजः दक्षिणे मे रघुवरः पश्चिमे पातु पावनः उत्तरे मे रघुपतिर्बालं दशरथात्मजः पतिं पालं दशरथात्मजः भ्रुवोर्दूर्वादलश्याम तयोर्मध्ये जनार्दनः श्रोत्रं मे पातु राजेन्द्रो दृशौ राजीवलोचनः घ्राणं मे पातु राजर्षिर्गण्डौ मे जानकीपतिः कर्णमूले करध्वंसी बालं मे रघुवल्लभः जिह्वां मे वाग्पतिः पातु दन्तपङ्क्ते रघुत्तमः ओष्ठौ श्रीरामचन्द्रो मे मुखं पातु परात्परः कण्ठं पातु जगद्वन्द्यः संस्कन्धौ मे रावणान्तकः धनुर्बाणधरः पातु भुजौ मे वालिमर्दनः सर्वाण्यङ्गुलिपर्वाणि हस्तौ मे राक्षसान्तकः वक्षो मे पातु काकुत्स्थः पातु मे हृदयं हरिः स्तनौ सीतापतिः पातु पार्श्वं मे जगदीश्वरः मध्यं मे पातु लक्ष्मीसो नाभिं मे रघुनायकः कौसल्येयः कटी पातु पृष्ठं दुर्गतिनाशनः गुह्यं पातु ऋषिकेशः सद्दिनी सत्यविक्रमः पुरुषारङ्गधरः पातु जानुनी हनुमत्प्रियः रङ्गे पातु जगद्व्यापी पादौ मे ताटकान्तकः सर्वाङ्गं पातु मे विष्णुः सर्वसन्धेन नामयः ज्ञानेन्द्रियाणि प्राणादीन् पातु मे मधुसूदना पातु श्रीरामभद्रो मे शब्दादीन् विषयानपि
द्विपदादीनि भूतानि मत्सम्बन्धीनि यानि च यामदग्नमहादर्पादलनः पातु दात्तानि मे ओमित्रिपूर्वजः पातु वागादीनीन्द्रियाणि च रोमाङ्कुराण्यशेषाणि पातु सुग्रीवराज्यदः वाङ्मनो बुद्ध्यहङ्कारैर्ज्ञानाज्ञानकृतानि च जन्मान्तरकृतानीह पापानि विविधानि च तानि सर्वाणि दग्ध्वासु हरकोदण्डकण्डनः पातु मां सर्वतो रामः शारङ्गबाणधरः सदा इति श्रीरामचन्द्रस्य कवचं वज्रसंहितं गुह्याद्गुह्यतमं दिव्यां सुदेशणमुनिसत्तमां यः पठेत् शृणुयाद्व्यापे श्रावयेद्वा स्वमाहितः स याति परमं स्थानं रामचन्द्रप्रसादतः महापातकयुक्तो वा गोघ्नो वा भ्रूणवः तथा श्रीरामचन्द्रकवचपठनात् शुद्धिमाप्नुयात् ब्रह्महत्यादिभिः प्रापापैर्मुच्यते नात्र संशयः भो सुतीक्ष्ण यथा पृष्ठं त्वया मम पुरा शुभं तदा श्रीरामकवचं मया ते विनिवेदितम् इति श्रीमदानन्दरामायणे मनोहरकाण्डे सुतीक्ष्णागस्य संवादे श्रीरामकवचं सम्पूर्णम्। ओम श्रीरामचन्द्रस्वामिने नमः। श्रीराम मङ्गलाशासनं प्रपत्तिमङ्गलं मङ्गलं गोसलेन्द्राय महनीय गुणात्मने चक्रवर्तितनूजाय सार्वभौमाय मङ्गलं वेदान्तवेद्याय वेदान्तवेद्याय मेघश्यामलमूर्तये पुंसां मोहनरूपाय पुण्यश्लोकाय मङ्गलं विश्वामित्रान्तरङ्गाय मिथिलानगरीपते भाग्यानां परिपाकाय भव्यरूपाय मङ्गलं पितृभक्ताय सततं भातृभिः सह सीतया नन्दिताखिललोकाय रामभद्राय मङ्गलं त्यक्तसाकेतवासाय चित्रकूटविहारिणे सेव्याय सर्वजनिनां धीरोदात्ताय मङ्गलं सौमित्रिणा च जानक्या चापबाणाधिधारिणे संसेव्याय सदा भक्त्या स्वामिने मम मङ्गलं दण्डकारण्यवासाय खारदूषणयत्रवे रुद्रराजाय भक्ताय मुक्तिदायास्तु मङ्गलं सादरं शबरी दत्त फलमूलभिलाषिणे सौलभ्यपरिपूर्णाय सत्योद्रिक्ताय मङ्गलं हनुं समद्वेताय अरीशाभीष्टदायिने वालिप्रमदनायास्तु महाधीराय मङ्गलं श्रीमते रघुवीराय सेतुल्लङ्घितसिन्धवे जितराक्षसराजाय रणधीराय मङ्गलं विभीषणकृते प्रीत्या लङ्काभीष्टप्रदायिने सर्वलोकशरण्याय श्रीराघवाय मङ्गलम् आगत्य नगरीं दिव्यामभिषिक्ताय सीतया राजाधिराजराजाय रामभद्राय मङ्गलम् ब्रह्मादिदेवसेव्याय ब्रह्मण्याय महात्मने जानकी प्राणनाथाय रघुनाथाय मङ्गलं श्रीसौम्यजामातृमुने कृपयास्मानुते विषे महते मम नाथाय रघुनाथाय मङ्गलं मङ्गलाजातनवरैर्मदाचार्य पुरोगमैः सर्वैश्च पूर्वैराचार्यैः स्वस्त्रुतायास्तु मङ्गलम् रम्यजामातृमुनिना मङ्गलाजातनं कृतं त्रैलोक्याधिपति श्रीमान् करोतु मङ्गलं सदा। ॐ श्रीरामचन्द्राय नमः। ॐ श्रीरामचन्द्राय नमः। ॐ श्रीरामचन्द्राय नमः। ॐ श्रीरामचन्द्राय नमः। श्रीरामहृदयं श्रीगणेशाय नमः। श्रीमहादेव उवाच
ततो राम स्वयं प्राह हनुमन्तमुपस्थितं शृणुयत्वं प्रवक्ष्यामि माह्यात्मानात्मपरात्मनाम् आकाशस्य यदा भेदश्रीविधो दृश्यते महान् जलाशये महाकाशस्तदवश्चिन्न एव हि प्रतिबिम्बाख्यमपरं दृश्यते त्रिविधं नभः उद्यवच्छिन्नदैचैतन्यमेकं पूर्णामथा परम् आभासस्वपरं बिम्बं भूतमेवं त्रिधाचितिः स्वाभासबुद्धे कर्तृत्व अविच्छिन्ने अविकारिणि साक्षिण्यारोप्यते भ्रान्त्या जीवत्वं च तदा बुधैः आभासस्तु मृषा बुद्धिरवेद्या कार्यमुच्यते अविच्छन्नं तु तद्ब्रह्मा विच्छेदस्तु विकल्पितः अविच्छिन्नस्य पूर्णेन एकत्वं प्रतिपद्यते तत्त्वमस्यादिवाक्यैश्च साभासस्याहमस्तदा ऐक्यज्ञानं यदोत्पन्नं महावाक्येन चोत्पन्ने चात्मनो सदा विद्या स्वकारैः स्वकार्यैश्च नश्यत्येव न संशयः एतद्विज्ञाय मद्भक्तो मद्भावायोपविपद्यते मद्भक्तिविमुखानां हि शास्त्रगतेषु मुह्यतां न ज्ञानं न च मोक्षं न ज्ञानं न च मोक्षः स्यात्तेषां जन्मशतैरपि इदं रहस्यं हृदयं ममात्मनो मयैव साक्षात्करितं तनातवानघ मद्भक्तिहीनाय शठाय न त्वया दातव्यमैन्द्रादपि राज्यतोऽधिकं श्री इति श्रीमदध्यात्मरामायणे बालकाण्डे श्रीरामहृदयं सम्पूर्णम्। ॐ श्रीरामचन्द्रस्वामिने नमः। ॐ श्रीरामचन्द्रस्वामिने नमः। ॐ सीतारामस्तोत्रं श्री सीतारामस्तोत्रम्। अयोध्यापुरनेतारं मिथिलापुरनायिकां राघवाणामलङ्कारं वैदेहानामलङ्क्रियं रघूणां कुलदीपं च निमेरां कुलदीपिकां सूर्यवंशसमुद्भूतं सोमवंशसमुद्भवां पौत्रं दशरथस्याद्यं पुत्रीं जनकभूपतेः वसिष्ठानुमताचारं यतानन्दमतानुगां कौसल्यागर्भसम्भूतं वेदिगर्भोदितां स्वयं पुण्डरीकविशालाक्षं पुरधिं देवरेक्षणां चन्द्रकान्ताननाम्भोजं चन्द्रबिम्बोपमाननां मत्तमातङ्गगमनं मत्तहंसवधूगतां चन्द्रनाथभुजामध्यं कुङ्कुमार्द्रकुचस्थले चापालङ्कृतहस्ताब्जं पद्मालङ्कृतपाणिकां शरणागतगोप्तारं प्रणिपादप्रसादिकां कालमेघनिभं रामं कार्तस्वरमसमप्रभां दिव्यसिंहासनासीनं दिव्यस्रग्वस्त्रभूषणाम् अनुक्षणं कर्कटाक्षाभ्याम् अन्योन्येक्षणकाङ्क्षिणौ अन्योन्य सदृशाकारौ त्रैलोक्यगृहदम्पते यमौ युवां प्रणम्याहं भजाम्यद्य कृतार्थताम् अनेन स्तौति यस्तुत्यां रामं सीतां च भक्तितः तस्य तौ तनुतां पुण्याः सम्पदः सकलार्धदा एवं श्रीरामचन्द्रस्य जानक्यास्य विशेषतः कृतं हनुमता पुण्यं स्तोत्रं सद्यो विमुक्तिदं यः पठेत् प्रातरुत्थाय सर्वान् कामान् अवाप्नुयात् इति हनुमत्कृतसीतारामस्तोत्रं सम्पूर्णम्। ॐ श्रीरामस्तोत्ररतनामस्तोत्रम्। श्रीरामो रामभद्रस्य रामचन्द्रस्य शाश्वतः राजीवलोचन श्रीमान् राजेन्द्रो रघुपुङ्गवः जानकी वल्लभो जैत्रो जितामित्रो जनार्दनः विश्वामित्रप्रियो दान्तश्चरणत्रणतत्परः
वाली प्रमदनो वाग्मी सत्यवाक्य सत्यवाक् सत्यविक्रमः सत्यव्रतो व्रतदला हनुमदाश्रितः कौशलेयकरध्वंसी विराधवद पंडितः विभीषण परित्राता हरकोदण्डकण्डनः सप्तदालप्रभेत्ता च दशग्रीवशिरोहरः यावदग्निमहादर्पदलनन्दं नन्दं महादर्पदलनदलनस्ताटकान्तकः वेदान्तसारो वेदात्मा भवरोगस्य भेषजं दोषणत्रिशिरो हन्ता त्रिमूर्तिस्त्रिगुणात्मकः त्रिविक्रमस्त्रिलोकात्मा पुण्यचारित्रकीर्तनः त्रिलोकरक्षको दण्डकारण्यकर्तनः अहल्याशापमनः पितृभक्तो वरप्रदः जितेन्द्रियोजितक्रोधोजितमित्रो जगद्गुरुः वृक्षवानरसङ्गादि चित्रकूटसमाश्रयः जयन्तत्राणवरदः सुमित्रा पुत्रसेवितः सर्वदेवादिदेवश्चामृतवानरजीवनः मायामारीचहन्ता च महादेवो महाभुजः सर्वदेवस्तुतः सौम्यो ब्रह्मण्यो मुनिसंस्तुतः महायोगी महोदारः सुग्रीवेप्सराज्यदः सर्वपुण्यादिकफलस्मृतः सर्वाघनाशनः आदिपुरुषः परमपुरुषो महापुरुष एव च पुण्यदो पुण्योदयो दयासारः पुराणपुरुषोत्तमास्मृतवक्त्रो मितभाषी पूर्वाभाषी च राघवः अनन्तगुणगम्भीरो धीरो दत्तगुणोत्तम माया मानुषचारित्रो महादेवादिपूजितः हेतुक्रोज्जितवाराशि हेतुकृज्जितवाराशिः सर्वचेतमयो हरिः श्यामाङ्गसुन्दरसौरप्रीतवासा धनुर्धरः सर्वयज्ञादिपो यज्वा जरामरणवर्जित शिवलिङ्गप्रतिष्ठाता सर्वावगुणवर्जितः परमात्मा परं ब्रह्म सच्चिदानन्दविग्रह परं ज्योति परं धाम पराकाश परात्पर परेश पारगः पारः सर्वदेवात्मकः परः एवं श्रीरामचन्द्रस्य नाम्नाम स्तोत्रं शतम् इति श्रीरामस्तोत्रनामस्तोत्रं सम्पूर्णम्। ओम श्रीरामचन्द्र परब्रह्मणे नमः। लोकाः समस्ता सुखिनो भवन्तु, लोकाः समस्ता सुखिनो भवन्तु, लोकाः समस्ता सुखिनो भवन्तु। ओम शांति शांति शांति। स्वस्ति।